Sangeeta ji, please go ahead. Namaskaram. Sri Gurubhyo Namaha. Welcome to the Festival of Oneness by Indica Moksha. Today we have Vidwan Karthik Sharma ji for this session. Let us welcome Karthik Sharma ji. I am audible? Can you hear me? Yes, go ahead. So let's start with a prayer. Vakratunda Mahakaya Surya Koti Samarprabha Nirvignam Kurume Deva Sarvakareshu Sarvada Ankikam Bhuvanam Yasya Vachikam Sarva Vangmayam Aharyam Chandra Tharadi Tvam Namaha Satvikam Shiva. Today Vidwan Karthik ji will be speaking on an argument to justify the creatorship of Ishvara. Before we begin the session, let's introduce Karthik Sharma ji. Vidwan Karthik Sharma is currently working as an assistant professor in Chinmaya Vishwavidyapith, situated in Kochi, Kerala. He completed his graduation and post-graduation in Advaita Vedanta from the Madras Sanskrit College, Mylapore. Karthik Sharma ji completed his traditional studies in Advaita Vedanta under Dr. K.S. Maheshwaran Nambudiri's guidance, completing all the 15 levels of exams, followed by the Mahapariksha in Advaita Vedanta at Kanchi Veda Vedanta Shastra Sabha, Tenali. He also learned Tarka Shastra in traditional style under Dr. K.E. Devananthan. He also learned advanced Vedanta texts under Mahabhadhyaya Dr. Mani Dravid Shastrigar. Karthik Sharma ji has participated as resource person in several Vyakyartha Sadhas, seminars, debates, and workshops across India. Karthik Sharma ji was honored with the Golden Ring by Mahasannidhanam Sringeri Mutt in the year 2019. He was also awarded with the title Advaita Vedanta Ratnam by Kanchi Mutt in 2019 and Advaita Vedanta Vidmaha by Indica Academy in the year 2021. He was also honored with the Vidyanidhi Puraskara by Sringeri Mutt in the year 2022. So let's welcome Vidwan Karthik Sharma ji once again. And Karthik ji, please go ahead. Gurur Brahma, Gurur Vishnu, Gurur Devo Maheshwara, Guru Sakshat Param Brahma, Tasmai Shri Gurave Namaha. Shruti Smriti Purananam Alayam Karunalayam, Namami Bhagavadpadam Shankaram Loka Shankaram, Shankaram Shankaracharyam Keshavam Badarayam, Sutra Bhashya Kratau Vande Bhagavantau Punah Punah. Shri Gurubhyo Namaha. Mama Dhvanihi Shruyate iti Chintayami. I hope my voice is audible. Yes, go ahead. प्रयोजनवत्वाधि करणम इति अयं विषयः ब्रह्मसूत्र भाष्यम् अनुसृत्य मया यथामति अस्मिन् संदर्भे निरूप्यते. शारीरकमीमांसायां 4 अध्यायाः वर्तन्ते. तत्र प्रथमाध्यायः समन्वयाध्यायः, द्वितीयाध्यायः अविरोधाध्यायः, तृतीयाध्यायः साधनाध्यायः, चतुर्थाध्यायः फलाध्यायः इत्येवम् अध्यायचतुष्टयम् अस्ति. तत्र एकैकस्मिन् अध्याये 4 पादाः अपि वर्तन्ते. तत्तत्पादेषु
केचन विचाराः प्रवृत्ताः, ये विचाराः अधिकरणम् इति संज्ञया व्यपदिश्यन्ते। तत्र प्रथमः अध्यायः मया उक्तः अयं समन्वयाध्यायः इति उक्तः। समन्वयाध्याये किम् आचार्यैः क्रियते इति चेत् सर्वेषां वेदान्तवाक्यानां ब्रह्मणि समन्वयः। सर्वाणि अपि वेदान्तवाक्यानि तात्पर्येण ब्रह्म एव, अद्वितीयं ब्रह्म एव प्रतिपादयन्ति इति अयं समन्वयः यः वर्तते सः समन्वयः प्रथमाध्याये स्थाप्यते। द्वितीयाध्याये कः व्यापारः क्रियते सूत्रकारैः एवं च भाष्यकारैश्च इति चेत् प्रथमाध्याये ये विषयाः प्रतिपादिताः तैः विषयैः सह यदि कश्चन विरोधः सम्भाव्यते तर्हि सम्भाव्यमानस्य तस्य विरोधस्य परिहारः प्रदर्श्यते द्वितीये अध्याये। तृतीयः अध्यायः अस्ति साधनाध्यायः। तत्र साधनसम्बन्धी, नाम्ना एव अवगम्यते, साधनसम्बन्धी विचारः क्रियते। चतुर्थाध्याये च फलसम्बन्धी विचारः क्रियते। तत्र मया अन्ततः गत्वा इतोपि विषयः नोच्यते तयोः विषयोः, यतोहि अयं प्रकृतः विषयः नास्ति इति कृत्वा। तर्हि वयम् इदानीं मया स्वीकृतः यः विषयः सः विषयस्तु द्वितीयाध्याये वर्तते, प्रयोजनवत्वाधिकरणम् इत्ययं विषयः। तर्हि द्वितीयाध्यायः मया उक्तः अयम् अविरोधाध्यायः। अविरोधाध्याये विरोधपरिहारः प्रदर्श्यते। अस्मिन्नप्यध्याये 4 पादाः वर्तन्ते। तत्र प्रथमे पादे कः परिहारः, कीदृशः परिहारः अस्ति इति चेत् स्मृतिन्यायविरोधपरिहारः क्रियते। अयमाशयः, यः समन्वयः, यः विषयः प्रतिपादितः प्रथमे अध्याये तस्य विषयस्य उपरि यदि स्मृत्या वा न्यायेन वा यदि कश्चन विरोधः स्फुरति तर्हि तस्य विरोधस्य परिहारः प्रथमे अध्याये प्रदर्श्यते। इति शब्देन सांख्यस्मृतिः, योगस्मृतिः इत्यादि स्मृतयः विवक्षिताः सन्ति। सांख्य योगसूत्राणि, सांख्यकारिका इत्येवम् इतरशास्त्रेषु एवं मन्वादिस्मृतयो वा भवन्तु, तासु स्मृतिषु यदि तादृशः कश्चन विषयः प्रतिपादितः अस्ति, यः विषयः प्रथमाध्याय प्रतिपादित विषयेण सह विरुध्यते तर्हि तस्य विरोधपरिहारः इदानीं कर्तव्यः। एवमेव न्यायविरोधोऽपि कर्तुम् इष्टः वर्तते प्रथमे पादे। द्वितीये पादे किं क्रियते इति चेत् सांख्यादिस्मृतीनां भ्रान्तिमूलत्वं प्रदर्श्यते। तृतीये अध्याये सृष्टिश्रुतीनां जीवात्मश्रुतीनां च परस्परं विरोधः परिह्रियते। चतुर्थे पादे च तत्र लिङ्गश्रुतयः वर्तन्ते, लिङ्गशरीरादिप्रतिपादकाः काश्चन श्रुतयः वर्तन्ते, तासां श्रुतीनां परस्पर विरोधपरिहारः क्रियते इत्येवं 4 पादानां गतिः। तत्र मया स्वीकृतम् इदम् अधिकरणं प्रथमे पादे वर्तते। प्रथमपादः किमर्थं प्रवृत्तः इति चेत् मया उक्तरीत्या स्मृतिन्यायविरोधपरिहाराय। अस्मिन् पादे सन्ति 13 अधिकरणानि। 13 अधिकरणेषु तत्र प्रथमम् अधिकरणद्वयं स्मृतिविरोधपरिहाराय प्रवृत्तः अस्ति। अवशिष्टानि अधिकरणानि यानि वर्तन्ते 11 अधिकरणानि, इमानि अधिकरणानि न्यायविरोधपरिहाराय इमानि अधिकरणानि प्रवृत्तानि सन्ति। तत्र मया स्वीकृतम् इदं प्रयोजनवत्वाधिकरणम् अस्य पादस्य 11 अधिकरणम् अस्ति। प्रयोजनवत्वाधिकरणम्। कस्यचित् न्यायस्य विरोधः अस्ति समन्वयेन सह
तथा च सति सः विरोधः परिहर्तव्यः इति आशयः। तर्हि तदिदम् अधिकरणम् आरब्धव्यमस्ति, प्रयोजनवत्वाधिकरणम्। तर्हि अधिकरणं यदि निरूपणीयं तर्हि तस्य अवश्यं पञ्च अङ्गानि निरूपणीयानि। विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं सङ्गतिश्चेति पञ्चाङ्गं शास्त्रेऽधिकरणं स्मृतम् इति स्मृत्यनुसारेण पञ्च अङ्गानि निरूपणीयानि वर्तन्ते। अस्तु, तर्हि अत्र कः विषयः अस्ति इति चेत् प्रथमे अध्याये ब्रह्मणः जगत्कारणत्वं निरूपितम्। जन्माद्यस्य यतः इति द्वितीये अधिकरणे एव ब्रह्म जगत्कारणं भवति इत्येवं रीत्या जगज्जन्मादिकारणत्वं ब्रह्मणः निरूपितम्। इदं यद् निरूपितम् अयम् अंशः इदानीं युक्त्या विरुध्यते इति कश्चन आक्षेपः क्रियते। कथम् इति चेत् भवतः सिद्धान्ते ब्रह्म कीदृशम् अभिमतमस्ति इति चेत् नित्यतृप्तं ब्रह्म अभिमतमस्ति। ब्रह्मणः किञ्चित् प्रयोजनसाकाङ्क्षत्वं कदापि भवितुं नार्हति। ब्रह्मणा तु प्राप्तव्यं किञ्चित् नास्ति, स तु अवाप्त सर्वकामः वर्तते। इतः परं कश्चन कामः तेन प्राप्तव्यः नास्ति, स तु तत्तु नित्यतृप्तं ब्रह्म वर्तते। नित्यतृप्तं ब्रह्म यद् वर्तते तद् जगज्जन्मादिकारणम् इति त्वया उच्यते, इदं तु नैव सङ्गच्छते। तर्हि नित्यतृप्ते ब्रह्मणि वेदान्तानां समन्वयः त्वया प्रदर्शितः। नित्यतृप्तं ब्रह्म सर्वेषां पदार्थानां कारणम् इति त्वया प्रथमे अध्याये उक्तम्। इदम् इदानीं विरुध्यते, युक्त्या सह विरुध्यते, न्यायेन सह अथवा तर्केण सह विरुध्यते। कीदृशस्तर्कः, कीदृशन्यायः अत्र विरोधं करोति इति चेत् यदि नित्यतृप्तं ब्रह्म भवति तर्हि कथं सृजति इत्येव इदानीं युक्तिः। नित्यतृप्तस्य ब्रह्मणः सृष्टृत्वमेव कथम् इति इदानीम् अत्र संशयः। तर्हि विषयस्तु वर्तते समन्वयः, तस्य समन्वयस्य इदानीं संशयः वर्तते नित्यतृप्तं ब्रह्म कथं सृजति इति। अस्तु, इदानीं मया केवलं संशयः अयं भवति इति उक्तं, परन्तु अत्र इदानीं पूर्वपक्षम् उक्त्वा अत्र अयं संशयः दृढीकर्तव्यः, पूर्वपक्षः दृढीकर्तव्यः अस्ति। एवम् अत्र पूर्वपक्षी वदति नित्यतृप्तं ब्रह्म जगत् सृष्टुं नैव अर्हति, यतो हि युक्तिविरोधो भवति। कथम् इति चेत् अस्माभिः लोके एका व्याप्तिः अवगता अस्ति। का व्याप्तिः वर्तते? या प्रेक्षावत् प्रवृत्तिः सा सर्वापि प्रयोजनोद्देशपूर्विका इति अस्ति काचित् व्याप्तिः। इदं यत्र यत्र धूमः तत्र तत्र वह्निः इति यथा व्याप्तिः वर्तते तद्वदेव अत्रापि इयं व्याप्तिः अस्माभिः अनुसन्धेया अस्ति। अत्र अस्ति एकं व्याप्यम्, अस्ति अपरं व्यापकम्। यत्र यत्र प्रेक्षावत् प्रवृत्तित्वम् इत्युक्ते या प्रवृत्तिः भवति सा सर्वापि प्रयोजनोद्देशपूर्विका। कः आशयः? सामान्यतः कश्चन यदि किञ्चित् करोति लोके तर्हि अवश्यं तत् किमर्थं सः कुर्यात् इति चेत् स्वस्य किञ्चित् प्रयोजनं प्राप्तुं। तथैव दृश्यते लोके देवदत्तः यदि किञ्चित् करोति तर्हि अवश्यं सः स्वस्य कृते किञ्चित् प्रयोजनम् उद्दिश्यैव करोति। तर्हि यत्र यत्र प्रवृत्तित्वम् अस्ति तत्र सर्वत्रापि प्रयोजनोद्देशपूर्वकत्वं तु वर्तते। अस्तु, तेन किम् इति चेत् यदि एवमस्ति तर्हि ब्रह्मणः या सृष्टिरूपा प्रवृत्तिः तत्रापि प्रवृत्तित्वमस्ति, व्याप्यं वर्तते। यदि व्याप्यमस्ति
तर्हि अवश्यं तत्र व्यापकमपि भवेत्। किं व्यापकमस्ति? प्रयोजनोद्देशपूर्वकत्वम्। तर्हि तेन किं लभ्यते? अवश्यं ब्रह्मापि यदि जगत् सृजति तर्हि अवश्यं ब्रह्म किंचित् प्रयोजनम् उद्दिश्यैव सृजति इति वक्तव्यम्। तथा च ब्रह्म अपि किंचित् प्रयोजनम् इच्छति इति आयातम्। अस्तु, तर्हि भवता एवं न वक्तव्यं मम इष्टापत्तिः अस्तु ब्रह्म किंचित् प्रयोजनम् उद्दिश्य जगत् सृजति इति अस्तु इति न वक्तव्यं। तथा सति ब्रह्मणः नित्यतृप्तत्वं निराकृतं स्यात्, गतं स्यात्, त्यक्तं स्यात्, अवाप्त सर्वकामत्वं त्यक्तं स्यात्। तथा सति प्रथमाध्याये समन्वयः प्रदर्शितः, सः भवता त्यक्तः स्यात्। अतः ब्रह्मणः नित्यतृप्तत्वं त्वया उपपादयितुं न शक्यते यदि ब्रह्मणः जगत् सृष्टृत्वम् उच्येत। अतः एवं रीत्या अनिष्टमेकम् आपादयति पूर्वपक्षी। परन्तु तदुपरि अस्माकं प्रश्नः भवितुमर्हति, एवं व्याप्तिः अस्ति वा, एवं नास्ति खलु काचित् व्याप्तिः इति अस्माकम् आक्षेपः भवितुमर्हति। उदाहरणं किमस्ति? कश्चन परमकारुणिकः अत्यन्तं दयालुः कस्मैचित् भिक्षुकाय किञ्चित् उपकारं करोति इति चिन्तयतु। कश्चन अस्ति भिक्षुकः, यः भिक्षां याचते मार्गे उपविशन्। अयं भिक्षुकः अनेन दयालुना दृष्टः सन् कृपया सः किञ्चित् तस्मै धनं ददाति। अस्य तु अवश्यं निश्चयः वर्तते, अयं भिक्षुकः अस्मिन् जन्मनि कदापि मम कृते उपकारं तु कर्तुं नैव शक्नोति, कदाचित् एकवारमेव अस्य दर्शनमपि स्यात्, इतः परम् अहं नैव पश्यामि, सोऽपि मां न पश्यति। अतः मम तु किञ्चित् प्रयोजनमेव नास्ति अस्मात् भिक्षुकात्। तथा निश्चित्यापि एतादृश दृढनिश्चयवान् अपि सः परमकारुणिकः तस्मै किञ्चित् यदि उपकारं करोति तर्हि इदानीम् इयं व्याप्तिः तत्र व्यभिचरिता। यतोहि अत्र तु प्रवृत्तित्वमस्ति, तत्र धनदानरूप प्रवृत्तौ प्रवृत्तित्वमस्ति, परन्तु प्रयोजनोद्देशपूर्वकत्वं तु नास्ति। स तु न प्रयोजनं किञ्चित् काङ्क्षति। तस्मात् एवं रीत्या व्याप्तिरेव नास्ति खलु। यदि एकत्र व्यभिचारः जातः तर्हि व्याप्तिर्नास्ति इत्यर्थः। यदि व्याप्तिर्नास्ति तर्हि भवता आपादनं कर्तुं न शक्यते। यतोहि भवता केनचित् हेतुना यदि किञ्चित् आपादनीयं तर्हि तत्र व्याप्तिरपेक्षिता। यत् आपादकं वर्तते, आपादकम् आपाद्यस्य व्याप्यं भवेत् इति अस्ति नियमः। यदि आपादकम् आपाद्यस्य व्याप्यं नास्ति तर्हि कथम् आक्षेपः कर्तुं शक्यते? सामानाधिकरण्यमात्रेण न आक्षेपः सम्भवति। तर्हि एकत्र तु व्यभिचारः अस्ति एव खलु। तर्हि सर्वापि प्रवृत्तिः प्रयोजनोद्देशपूर्विका इति व्याप्तिर्नास्ति खलु। तर्हि भवता तु मदुपरि आक्षेपः कर्तुं न शक्यते खलु इति प्रश्नः भवेत्। तदुपरि इदमेव समाधानं सर्वैरपि बुद्धिमद्भिः पुरुषैः चिन्तनीयमस्ति। किम् इति चेत् तथा न, अयमपि परमकारुणिकः वर्तते, सः किमर्थं तस्मै उपकारं करोति इति चेत् तस्य भिक्षुकस्य दुःखम् असहमानः अयं स्वस्य मनसः व्याकुलतां निवर्तयितुं खलु उपकारं करोति। यद्यपि अयं भिक्षुकः साक्षात् अस्मै किञ्चित् प्रत्युपकारं न कुर्यात्, प्रत्युपकाररूपं प्रयोजनं तु अयं नेच्छति चेदपि स्वस्य मनोव्याकुलता निवृत्त्यर्थमेव अयं करोति। तर्हि स्वस्य मनोव्याकुलता निवृत्तिरूपं यत् प्रयोजनम्, इदं प्रयोजनं तु सः इच्छत्येव, इदं न केनापि निराकर्तुं शक्यम्। यतोहि मनः व्याकुलमिति कृत्वा एव सः तत् करोति। तस्मात् किञ्चित् प्रयोजनम् उद्दिश्य एव सः करोति इति अवश्यम् अङ्गीकर्तव्यम्।
परन्तु तदुपरि अपि कदाचित् संशयः स्यात्। अस्तु, भिक्षुकदृष्टान्तः न स्यात् कदाचित्, परन्तु मातुः या स्वपुत्रस्य कृते प्रेम्णा या प्रवृत्तिः दृश्यते तादृश प्रवृत्तौ तु स्वप्रयोजनोद्देशपूर्वकत्वं तु नास्ति खलु। यतोहि माता तु तस्य अत्यन्तं स्नेहं प्रकटयति पुत्रे अथवा स्व अपत्ये यत् प्रयोजनम् अनुद्दिश्य एव सर्वं करोति इति प्रसिद्धिरस्ति। तर्हि अवश्यं तत्र मातृप्रवृत्तौ प्रवृत्तित्वम् अस्ति, प्रेक्षावत् प्रवृत्तित्वं तु वर्तते, बुद्धिमत् प्रवृत्तित्वं तु वर्तते, परन्तु प्रयोजनोद्देशपूर्वकत्वं तु नास्ति। तर्हि स्वप्रयोजनोद्देशपूर्वकत्वं नास्ति, परन्तु व्याप्यं तु वर्तते इति कृत्वा पुनः अयं नियमः व्यभिचरित पुनः अयं नियमः व्यभिचरित एव स्यात् खलु इति प्रश्नः। तत्र उच्यते तदपि न, इदं तु लोकप्रसिद्धिमात्रम्। मातुः अपि स्व अपत्ये अत्यन्तं प्रेम वर्तते, तच्च प्रेम स्वप्रयोजनोद्देशपूर्वकं नास्ति इति या प्रसिद्धिः सापि प्रसिद्धिमात्रम् इत्येव युक्तिविचारकैः अवगन्तव्यमस्ति। यतोहि श्रुतिरपि इदं वदति, इमां युक्तिं वदति, आत्मनस्तु कामाय सर्वं प्रियं भवति इति। सर्वमपि वस्तु अस्माकं प्रियं कुतः अस्ति इति चेत् यदि मम तत् किञ्चित् प्रयोजनं करोति, यदि मम तत् किञ्चित् प्रयोजनं करोति तावत्पर्यन्तमेव तद्वस्तु मम प्रियं भवति, अन्यथा तु प्रियं तन्नैव भवति। पुत्रोऽपि लोके द्रष्टुं शक्यते, यदि मातुः प्रतिकूलो जातः तर्हि अवश्यं मातुः अपि पुत्रे द्वेषः स्यादेव। अतः यावत्पर्यन्तं किञ्चित् वस्तु लोके अस्माकम् अनुकूलं प्रतिभाति तावत्पर्यन्तमेव तदुपरि प्रेम, अन्यथा तु तत्र प्रेम न। यदि एवं रीत्या निरुपाधिकं प्रेम स्वस्वरूपे एव वर्तते इत्येव खलु अस्माकं सिद्धान्तः। आत्मनः स्वरूपम् आनन्दस्वरूपं, तस्मिन् आनन्दस्वरूपे अस्माकं निरुपाधिकं प्रेम वर्तते, तद्विहाय अन्यत्र सर्वत्रापि न निरुपाधिकं प्रेम वर्तते। अतः पुत्रेपि निरुपाधिकं प्रेम अस्ति इति न युक्त्या वक्तुं शक्यते। तस्मात् तत्रापि यत् प्रेम तत् कुतः इति चेत् तद् मम अनुकूलम् अस्ति इति कृत्वा, अयं मम अनुकूलः अस्ति इति कृत्वा, तस्मात् तत्रापि या प्रवृत्तिः सा अपि प्रवृत्तिः अवश्यं सः केनचित् रूपेण वा मम मनः सन्तोषं तु करोति इति कृत्वा एव, तस्मात् तत्रापि प्रयोजनोद्देशपूर्वकत्वम् अस्त्येव। तथा च यत्र यत्र प्रेक्षावत् प्रवृत्तित्वं तत्र सर्वत्रापि प्रयोजनोद्देशपूर्वकत्वम् इति व्याप्तिः वर्तते। तथा च एतादृशव्याप्तिबलादेव इदानीम् अयम् आक्षेपः कर्तुं शक्यते, किम् इति चेत् ईश्वरस्य या प्रवृत्तिः सा प्रवृत्तिः अपि प्रयोजनोद्देशपूर्विका भवति, तस्मात् ईश्वरस्यापि नित्यतृप्तत्वं व्याहन्येत इति। इदानीम् अयमेकः परिहारस्तु कर्तुं शक्यते। एवं अस्मादाक्षेपात् किञ्चित् मोक्षं प्राप्तुम् एवं वदामः, ब्रह्मणः सृष्टिः उन्मत्तप्रवृत्तिवदस्तु इति। कः आशयः? भवता तु किमुच्यते, यत् ब्रह्मणः प्रवृत्तिः यदि प्रेक्षावत् प्रवृत्तिः स्यात् तर्हि ब्रह्मणः प्रवृत्तिः प्रेक्षावत् प्रवृत्तिः इति कृत्वा अवश्यं तत्र किञ्चित् प्रयोजनं भवेत्। अतः ब्रह्मणः प्रवृत्तिः प्रेक्षावत् प्रवृत्तिः मास्तु, किन्तु उन्मत्तवत् प्रवृत्तिरस्तु। उन्मत्तस्तु
बुद्ध्यपराधात् तादृशमपि बहु चेष्टां करोति यस्याः चेष्टायाः न किञ्चित् स्वप्रयोजनोद्देशनमस्ति। तर्हि स्वप्रयोजनम् अनुद्दिश्यापि बहु किञ्चित् करोत्येव कश्चन उन्मत्तः, तद्वत् ब्रह्मापि उन्मत्तवत् यत्किञ्चित् सृजतु इति अस्तु इति आक्षेपः। तत्र एवं समाधानं तु न युक्तं, यतोहि यदि उन्मत्तवत् प्रवृत्तिः यदि ब्रह्मणः अङ्गीक्रियेत तर्हि किं स्यात्? सर्वज्ञत्वं ब्रह्मणः त्वया परित्यक्तं स्यात्। कीदृशे ब्रह्मणि समन्वयः त्वया प्रदर्शितः? सर्वज्ञे ब्रह्मणि। इदं तु अर्थात् त्वया निरूपितमेव। प्रथमे अध्याये एव जन्माद्यस्य यतः इत्यस्मिन् अधिकरणे यदा जगज्जन्मादिकारणत्वं व्युत्पादितं त्वया, इदं च जगज्जन्मादिकारणत्वं सर्वज्ञत्वं विना नोपपद्यते इति कृत्वा सर्वज्ञत्वमपि तस्मिन्नेव अधिकरणे निरूपितमस्ति। तर्हि ब्रह्मणः सर्वज्ञत्वं तव इष्टम्, इदं च सर्वज्ञत्वं त्वया उपपादयितुं न शक्यते इति उन्मत्तवत् प्रवृत्तिः स्यात्। यतोहि उन्मत्तवत् प्रवृत्तौ ज्ञानं नापेक्षितं, ज्ञानं विनापि सः किञ्चित् चेष्टां करोति इत्यायातं, तथा च नैव उन्मत्तप्रवृत्तिवत् भवितुमर्हति इति आशयः। तथा च पूर्वपक्षस्य आशयः एवं संग्रहेण वक्तुं शक्यते, ब्रह्मणः प्रयोजनं त्वया अंगीक्रियते वा न वा। यदि सृष्टौ यदि ब्रह्मणः किञ्चित् प्रयोजनं त्वया यदि अंगीक्रियते तर्हि ब्रह्मणः नित्यतृप्तत्वं न स्यात्। यदि अंगीक्रियते, यदि नांगीक्रियते तर्हि मया प्रदर्शितायाः व्याप्तेः व्यभिचारः स्यात्। यदि उन्मत्तवत् प्रवृत्तिरङ्गीक्रियते तर्हि सर्वज्ञत्वं न स्यात्। तथा च तव का गतिः इति पूर्वपक्षस्य अस्य संग्रहः। अयमेव पूर्वपक्षः सूत्रेण प्रतिपाद्यते, न प्रयोजनवत्वात् इति। न प्रयोजनवत्वात् इति सूत्रम्, अनेन सूत्रेण अयं पूर्वपक्षः उपस्थाप्यते। सूत्रस्य अर्थः कः? ब्रह्मा जगत् सृजति इति न कुतः? प्रयोजनवत्वात् प्रवृत्तीनां। प्रयोजनवत्वात् प्रवृत्तीनाम् इति अर्थविवरणेन किं सूत्रेण प्रतिपाद्यते? पूर्वपक्षिणा सिद्धान्तिनः उपरि आक्षेपं कर्तुम् अपेक्षिता या व्याप्तिः, तस्याः सा व्याप्तिः अत्र सूत्रेण प्रतिपाद्यते प्रयोजनवत्वादित्यनेन अंशेन। प्रवृत्तीनाम् इति पदम् अध्याहर्तुं शक्यं भाष्यानुसारं, तथा च प्रयोजनवत्वात् प्रवृत्तीनाम् इत्युक्ते यत्र यत्र प्रवृत्तित्वं तत्र सर्वत्रापि प्रेक्षावत् प्रवृत्तित्वम् इत्यपि योजनीयम् उन्मत्तप्रवृत्तिवारणाय। तर्हि यत्र यत्र प्रेक्षावत् प्रवृत्तित्वं तत्र तत्र प्रयोजनोद्देशपूर्वकत्वम् इति अस्ति व्याप्तिः। तथा च कीदृशः अनुमानप्रयोगः अत्र पूर्वपक्षिणा विवक्षितः इति चेत्, ब्रह्म प्रयोजनं विना न सृजति। कुतः? अभ्रान्तचेतनत्वात् सम्मतवत् इति अनुमानप्रयोगः। ब्रह्म इति पक्षः, इदं च ब्रह्म प्रयोजनं विना न सृष्टुमर्हति जगत्। तर्हि प्रयोजनं विना न सृजति इति इदं साध्यं, प्रयोजन उद्देशं विना न सृजति इत्यर्थः। हेतुः कः अस्ति? अभ्रान्तचेतनत्वं। दृष्टान्तः वर्तते कश्चन देवदत्तादिः यः प्रेक्षावान् सम्मतः। तर्हि देवदत्ते किं वर्तते? सः अभ्रान्तचेतनः अस्ति। सः तु न भ्रान्तः, न उन्मत्तः, न वा भ्रान्तः, चेतनश्च सः वर्तते। तर्हि अभ्रान्तचेतनत्वं तत्र वर्तते। तर्हि प्रयोजनोद्देशं विना सृष्टृत्वं तु तत्र नास्ति। यतोहि देवदत्तः प्रेक्षावान् यदि किञ्चित् सृजति तर्हि प्रयोजनम् उद्दिश्यैव सृजति।
तर्हि इदमपि ब्रह्म अभ्रान्तम् इदं च ब्रह्म चेतनं तस्मात् अभ्रान्तचेतनत्वम् इति हेतुः ब्रह्मणि वर्तते तस्मात् अवश्यं प्रयोजनम् अनुद्दिश्य सृजति इति ब्रह्म न कल्पयितुं शक्यते अस्माभिः तस्मात् अयम् अनुमानप्रयोगः सिद्धान्तिनः अनिष्टं किञ्चित् साधयति इति आशयः। एवं पूर्वपक्षे प्राप्ते अत्र सिद्धान्तः उच्यते लोकवत्तु लीलाकैवल्यम् इति सिद्धान्तसूत्रम् आरभ्यते। अत्र तर्हि कीदृशः परिहारः सिद्धान्तिनः कर्तव्यः अस्ति इति तन् मनसि निधाय तदनुसारेण सूत्रयोजना कर्तव्या अस्ति। पूर्वपक्षिणा तु आपादनं कर्तुम् एका व्याप्तिः उक्ता या प्रेक्षावत् प्रवृत्तिः सा सर्वापि प्रयोजनोद्देशपूर्विका। तर्हि यत्र यत्र प्रेक्षावत् प्रवृत्तित्वम् अस्ति तत्र सर्वत्रापि प्रयोजनोद्देशपूर्वकत्वम् अस्ति इति इयमेव व्याप्तिः। यदि अस्याः व्याप्तेः उपरि व्यभिचारः प्रदर्श्यते यदि अयं नियमः कश्चन नास्ति इति अस्माभिः साध्यते तर्हि पूर्वपक्षिणः या युक्तिः सा युक्तिस्तु दुर्बलीकृता भवति तर्हि पुनः आक्षेपः अपि नैव कर्तुं शक्यते। तदर्थम् अत्र व्यभिचारः प्रदर्श्यते अस्य नियमस्य तदर्थम् इदं सूत्रम्। लोकवत्तु लीलाकैवल्यम्। कः आशयः? कुत्र व्यभिचारः प्रदर्श्यते इति चेत् लीलासु व्यभिचारः प्रदर्श्यते। अहम् आदौ कानि तानि स्थलानि इति वदामि, कीदृशेषु स्थलेषु तत्र व्यभिचारः प्रदर्शयितुं शक्यते। तत्र प्रथमं स्थलं वर्तते यादृच्छिकी क्रिया, द्वितीयं स्थलं वर्तते स्वाभाविकी क्रिया, तृतीयं स्थलमस्ति विलासः। तर्हि यादृच्छिकक्रियासु स्वाभाविकक्रियासु विलासे च अस्य नियमस्य व्यभिचारः भवति इति सिद्धान्ती वदति। कः आशयः इति चेत् अत्र यादृच्छिकी क्रिया इत्यनेन कीदृशी क्रिया अभिमता इति चेत् या क्रिया नियतनिमित्तं विना संभवति तदा तदा तादृशी क्रिया यादृच्छिकी क्रिया इति शब्देन उच्यते। कथमस्ति? उदाहरणं किमस्ति? सम्भाषणकाले वयम् अङ्गुल्यादिचेष्टां कुर्मः। इदमेकम् उदाहरणं यादृच्छिकक्रियायाः। तर्हि सम्भाषणकाले यद् अङ्गुल्यादिचेष्टा अस्माभिः क्रियमाणा, प्रायेण सर्वैः क्रियमाणा, इयं या चेष्टा अस्माभिः क्रियमाणा, अस्यां वयम् इमां चेष्टां कुर्मः यदा तदानीं वयं तन्न प्रयोजनोद्देशपूर्वकं तत् कुर्मः। न किञ्चित् प्रयोजनं विचिन्त्य वयं हस्तादीनां चेष्टा अथवा अङ्गुल्यादीनां चेष्टां कुर्मः, किन्तु तत् स्वतः भवति। तर्हि एतादृशचेष्टासु किं वर्तते? प्रेक्षावत् प्रवृत्तित्वं तु वर्तते, प्रेक्षावन्तोऽपि कुर्वन्त्येव। तर्हि प्रेक्षावत् प्रवृत्तित्वम् अस्ति चेदपि किं नास्ति? प्रयोजनोद्देशपूर्वकत्वं तु नास्ति। इति कृत्वा प्रयोजनोद्देशपूर्वकत्वाभाववती एतादृशचेष्टासु प्रेक्षावत् प्रवृत्तित्वं तु वर्तते इति कृत्वा अस्याः व्याप्तेः अस्मिन् स्थले व्यभिचारो भवति। एवमेव स्वाभाविकी क्रिया इत्यनेन किं विवक्षितम् इति चेत् अस्माकं जीवनस्थितिहेतुः यावद्वस्तुभावी उच्छ्वासप्रश्वासादिरूपा क्रिया। वयं यदा उच्छ्वासं प्रश्वासं च कुर्मः तत्रापि वयं प्रयोजनम् उद्दिश्य नैव कुर्मः।
न प्रयोजनान् तस्य प्रयोजनं नास्ति इति नोच्यते, प्रयोजन निराकरणं नैव क्रियते। पूर्वपक्षिणा यदुक्तं तस्य खलु नियमस्य व्यभिचारः प्रदर्शनीयः। पूर्वपक्षिणा तु किमुक्तं, यत्र यत्र प्रेक्षावत् प्रवृत्तित्वं तत्र तत्र प्रयोजनोद्देशपूर्वकत्वम् इति पूर्वपक्षिणा उक्तं। तर्हि अस्याः खलु व्याप्तेः व्यभिचारः प्रदर्शनीयः अस्ति। अत्र तु एतादृशी या क्रिया वर्तते, श्वास प्रश्वासादि रूपा क्रिया, अस्यां क्रियायां तु प्रयोजनोद्देशपूर्वकत्वं तु नास्ति, वयम् उद्दिश्य न कुर्मः। तथापि तत्र प्रेक्षावत् प्रवृत्तित्वं तु वर्तते। तर्हि व्यापकं नास्ति, व्याप्यं तु वर्तते। तस्मात् अस्य नियमस्य व्यभिचारः अस्मिन् स्थले भवति। तृतीयं स्थलम् इदमपि तृतीयं समीचीनं स्थलं, विलासरूपक्रियायामपि इदानीं व्यभिचारः भवति। कीदृशः विलासः अस्ति इति चेत्, तत्र यदा अत्यन्तं सुखोद्रेकः भवति, लोके अस्माभिः किञ्चित् अत्यन्तं सुखं प्राप्तम्, अत्यन्तं प्रियं वस्तु प्राप्तं, तादृशम् अत्यन्तं प्रियं वस्तु यदा प्राप्यते तदानीं कश्चन गानं वा गायति, नृत्यं वा करोति इति लोके दृश्यते, अथवा अन्यत् किञ्चित् करोति इति दृश्यते। प्रायेण नृत्यं गानं च अति प्रसिद्धम् अत्यन्तसुखोद्रेककाले। तर्हि अत्यन्तसुखोद्रेककाले अस्माभिः क्रियमाणं यत् गान नृत्यादिरूपं यत् कर्म, एतादृशं यत् कर्म वर्तते, इदं प्रयोजनोद्देशपूर्वकं न क्रियते। प्रयोजनं प्राप्तम् इति कृत्वा इदम् अस्माभिः क्रियते, न तु प्रयोजनं किञ्चित् उद्दिश्य इदं क्रियते। अत एव लोके अत्यन्तम् आह्लादेन नृत्यं वा गानं वा यः करोति तं प्रति वयं न पृच्छामः किमर्थं गीयते, किमर्थं नृत्यते इति, किन्तु किं तस्य कारणम् इत्येव लोके जिज्ञासा भवति। प्रश्नोऽपि तथा, तदपि स्वरसमिति। तथा च इदं लोके प्रसिद्धं यत् अत्यन्तसुखोद्रेककाले क्रियमाणं यत् नृत्यगानादिरूपं, तत्र अणु अपि प्रयोजनं नैव सम्भावयितुं शक्यते इति कृत्वा तत्र प्रयोजनोद्देशपूर्वकत्वं तु नास्ति, परन्तु प्रेक्षावत् प्रवृत्तित्वं तु वर्तते। तस्मात् प्रयोजनोद्देशपूर्वकत्वाभाववति तत्र प्रेक्षावत् पूर्वकत्वम् अस्ति इति कृत्वा व्यभिचारः अस्ति इति अस्मिन्नपि स्थले व्यभिचारः। इदं स्थलत्रयम् अत्र सूत्रकारैः प्रदर्शितमस्ति। लोकवत्तु लीलाकैवल्यम् इत्यत्र। अत्र लीलाकैवल्यम् इत्यत्र कैवल्यम् इति तु ष्यञ्प्रत्ययः वर्तते। अयं ष्यञ्प्रत्ययः स्वार्थे विवक्षितः, न तु भावार्थे। कैवल्यं नाम केवलम् इत्यर्थः। वैशेष्यात् तु तद्वादस्तद्वादः इति वैशेष्यम् इत्यत्र यथा ष्यञ्प्रत्ययः विशेषः इत्यस्मिन् अर्थे वर्तते, तद्वत् कैवल्यं नाम केवलम् इत्यर्थः। लोकवत् नाम लोके यथा केवला लीला दृश्यते खलु, तादृश केवल लीलायां व्यभिचारः इति सूत्रस्य अर्थः। लीला इति पदस्य अर्थद्वयं प्रसिद्धमस्ति। लीला क्रिया विलासश्च इति स्मृत्यनुसारेण लीला इति शब्दस्य विलासः इत्यपि अर्थः अस्ति, क्रिया इत्यपि अर्थः अस्ति। अर्थद्वयमपि सूत्रकारैः विवक्षितम् इति ज्ञायते। क्रिया अपि कीदृशी क्रिया विवक्षिता, विलासोऽपि कीदृशः विलासः विवक्षितः इत्यपि किञ्चित् चिन्तनीयमस्ति। विलासः द्विविधः भवति। प्रयोजनोद्देशपूर्वकः तदपूर्वकश्च। प्रयोजनोद्देशपूर्वकः विलासः कः भवति इत्युक्ते तत्र उद्यानविहारादिरूपः व्यवहारः। कश्चन उद्यानविहारेषु अत्यन्तं समस्त अवाप्तकामोऽपि राजा अमात्यो वा यदा उद्यानविहारं करोति, तादृश उद्यानविहाररूपक्रियायाम् अपि स्वल्पं किञ्चित् प्रयोजनं कदाचित् स्यात् इति कृत्वा तत्र व्यभिचारः प्रदर्शयितुं न शक्यते। अयं विलासस्तु सप्रयोजनः विलासः।
अतः निष्प्रयोजनः यः विलासः सः एव विलासः अत्र स्वीकर्तव्यः अस्ति। सः कीदृशः विलासः अस्ति इति चेत् अत्यन्तं सुखोद्रेके सति हासगानादिरूपः विलासः। अतः स एव विलासः स्वीकर्तव्यः इत्येतदर्थम् अत्र कैवल्यम् इति विशेषणं दत्तम्। तर्हि कैवल्यम् इति विशेषणेन सप्रयोजनविलासः न स्वीकर्तव्यः किन्तु निष्प्रयोजनविलासः इत्यवगम्यते। एवमेव विलासः इति शब्दस्य यदि क्रिया इति अर्थः स्वीक्रियते, क्रियापि द्विविधा भवति, सप्रयोजना निष्प्रयोजना च। सप्रयोजनक्रिया भवति ग्रामगमनादिरूपा क्रिया। कश्चन ग्रामं गच्छति, तच्च ग्रामगमनं किञ्चित् प्रयोजनाय। परन्तु निष्प्रयोजनापि क्रिया भवति, सा एव क्रिया मया पूर्वोक्ता यादृच्छिकी क्रिया भाषणकाले अङ्गुलीचेष्टादिरूपा, स्वाभाविकी क्रिया श्वासप्रश्वासादिरूपा च। तर्हि उभयत्रापि उभयमपि निष्प्रयोजनक्रिया भवति, तर्हि उभयत्रापि प्रयोजनोद्देशपूर्वकत्वं नास्ति इत्यर्थः। तर्हि यादृच्छिकक्रियासु स्वाभाविकक्रियासु एवमेव हासगानादिरूप विलासे च प्रेक्षावत् प्रवृत्तित्वम् अस्ति, परन्तु प्रयोजनोद्देशपूर्वकत्वं नास्ति इति कृत्वा पूर्वपक्षिणा उक्तायाः व्याप्तेः व्यभिचारो भवति। तस्मात् पूर्वपक्षिणा उक्तः नियमः न सेत्स्यति इति कृत्वा ते तं नियमं स्वीकृत्य अत्र आक्षेपः कर्तुं न शक्यते। वस्तुतस्तु इदमपि न विस्मर्तव्यं किम् इति चेत् इदम् अयं सर्वोऽपि प्रपञ्चः मिथ्याभूतः अविद्याकल्पितः। तर्हि अविद्याकल्पिते वस्तुनि प्रयोजनापेक्षापि नैव भवितुमर्हति इति कृत्वा अत्र आक्षेपोऽपि न युज्यते। यदा वयं स्वप्ने यत्किञ्चित् पश्यामः, रथादिसृष्टिः भवति, अथवा तत्र रज्जुं दृष्ट्वा सर्पादिभ्रमश्च यदा भवति, तदानीं भ्रमोत्पत्तौ किं प्रयोजनम् इति न कोऽपि प्रेक्षावान् बुद्धिमान् पृच्छति। तर्हि अविद्याकल्पितेषु वस्तुषु प्रयोजनं नैव प्रष्टव्यम्। अविद्या तु स्वाभाविकी, स्वयमेव तत् कार्योन्मुखं भवति। अविद्या कार्योन्मुखी भवति, कार्यं च जनयति। अतः तत्र प्रयोजनापेक्षापि वस्तुतः नास्ति इति कृत्वा अयम् आक्षेपोऽपि यद्यपि वस्तुतः न समीचीनः, तथापि तदिदं समाधानम् अनुक्त्वा एवं रीत्या समाधानम् अत्र भाष्यकारैः एवं व्याख्याकारैश्च सम्यक् निरूपितमस्ति। इति अयं सिद्धान्तः अत्र दृढीकृतः। तर्हि मया केवलम् इदानीं सङ्गतिः वक्तव्या अस्ति, तावता सङ्गतिम् उक्त्वा अहम् अत्र विरमामि। अस्य अधिकरणस्य अध्यायसङ्गतिस्तु वर्तते, यतोहि इदम् अधिकरणं विरोधपरिहाराय प्रवृत्तमस्ति। तर्हि विरोधपरिहाराय प्रवृत्तम् इदम् अधिकरणम् इति कृत्वा प्रथमे अध्याये अस्य अधिकरणस्य निवेशः युज्यते। प्रथमः पादस्तु स्मृतिन्यायविरोधपरिहाराय प्रवृत्तः। इदम् अधिकरणं न्यायविरोधं परिहरति इति कृत्वा प्रथमे पादे अस्य अधिकरणस्य निवेशः युक्तः अस्ति। श्रुतिसम्बन्धः विचारः क्रियते इति कृत्वा श्रुतिसङ्गतिरपि वर्तते। पूर्वेण अधिकरणेन सह अत्र आक्षेपकी सङ्गतिरस्ति। पूर्वम् अधिकरणं तु सर्वोपेताधिकरणं ब्रह्मणः शरीराद्यभावेपि सृष्टृत्वं साधितं पूर्वस्मिन् अधिकरणे तदिदानीम् आक्षिप्यते। शरीरादि सद्भावेपि ब्रह्मणः सर्वं सृष्टुं शक्तिरस्ति चेदपि शक्तिमान् अपि ईश्वरः शक्तिमदपि ब्रह्म सृजति इति वक्तुं न शक्यते। यतोहि प्रयोजनवत्वं यदि स्यात् तर्हि पुनः ब्रह्मणः नित्यतृप्तत्वं हीयेत इति कृत्वा अयम् आक्षेपः अस्मिन् अधिकरणे क्रियते इति कृत्वा इयम् आक्षेपसङ्गतिः अत्र भवति। यदा एकम् अधिकरणं समाप्य उत्तरम् अधिकरणम् आरभ्यते, तयोः अधिकरणयोः तयोः विचारयोः कः सम्बन्धः इति वक्तव्यम्। तर्हि प्रकृते पूर्वेण अधिकरणेन सह अस्य अधिकरणस्य इदानीम् आक्षेपकी सङ्गतिः भवति इति कृत्वा आक्षेपकी सङ्गतिरपि भवति बोध्या। तथा च मया विषयः पूर्वपक्षः सिद्धान्तः सङ्गतिश्च निरूपिता अस्ति। फलं तु स्वयम् ऊह्यम्, ईश्वरसिद्धिः सिद्धान्ते फलम्, ईश्वरस्य जगत्कारणत्वसिद्धिः सिद्धान्ते फलम् इति फलमपि अस्य अधिकरणस्य वर्तते इति एतावदुक्त्वा मम विषयं
अत्र अहम् उपसंहरामि. So, Sangeeta ji, shall I summarize whatever Yes, that I... go ahead. Yeah. So, as I started, I'll be summarizing whatever that I have expounded so far in English. So there are 4 adhyayas in the Brahma Sutras. That is the Samanvaya Adhyaya, Avirodha Adhyaya, Sadhana Adhyaya, and the Bhaladhyaya. In Samanvaya Adhyaya, what does the Sutrakara does is that he proved that each and every verbal statement which belongs to the Veda does expound the Brahman, the Advitiyam Brahman. This was the process that was going on across all the adhikaranas which belong to the first adhyaya. In the second adhyaya, what does the Sutrakara, what is the process that is going on in the second adhyaya is that if there are any contradictions to the established fact of the first adhyaya, then this contradiction has to be removed. That is the purpose of the second adhyaya. In the second adhyaya itself, there are 4 padas, and the purpose of the first pada is to remove all kinds of contradictions that may be raised against the established fact, which has raised because of the smritis or the nyayas. When we say the smriti, we are referring to the Sankhya Smriti, Yoga Smriti, or Manvadi Smriti. So if there are any contradictory concepts expounded in those smritis, then that contradiction with the verbal statements in Veda has to be removed. And also, if there are any logical contradictions, then that logical contradiction is also to be removed. This is the purpose of the first pada in the second adhyaya. And the adhikarana, the topic that I have selected is from the first pada, and which is the Prayojanavatva adhikarana. So in this adhikarana, what is the objection of the Purvapakshi? What is the logic that is in contradiction with the established fact? Is that in the first adhyaya, it was established that the Brahman is the creator of all the universe, and that Brahman is also an ever contented, that it does not wish for anything. It is avapta sarvakamaha nityadrittaha. So it is not possible for us to agree the creatorship of Ishvara, because if Ishvara is agreed as the creator of all the cosmos, then we have to agree that he is doing this activity with a motive, because this is a common experience that we all share, that whatever activity, whatever action is done by an intelligent entity, it is always preceded by a motive. So if the Brahman is creating all the cosmos, then we have to agree that he is doing with a motive. So he is not ever content, he wished for something. So there are some entities which he wished to achieve. That should be the motive. So this is the argument of the Purvapakshi. And what does the Siddhanti says? That this cannot be a logic, because see, whenever you have to accuse something, whenever you have to claim something, that evidence that you use to claim should be an invariable coexistent of the claim. For example, if you are claiming the existence of a fire in a mountain by the existence of a smoke, then that smoke should be an invariable coexistent of that fire. Then only we can claim that since I perceive the existence of smoke, then there should be the fire. In the same way, if we have to claim or accuse that because the Brahman is performing an action, it should be always preceded by a motive. So if you have to make this accusation, then what you should prove is that there should be an invariable coexistence between the action and the motive, which is not true. So if there are some actions which are performed without an intention to achieve something, without a motive, then this
argument won't be a sound argument, so you cannot use this argument to claim something. This is the stand of the Siddhanti. And in order to show that this is not a sound argument, what does the Siddhanti says is that Siddhanti shows 3 instances where these activities which are done without any motive. So the first Drishtanta or the first plot that the Siddhanti shows is the action of the Yadrichiki Kriya. So the Yadrichiki Kriya, which is the Anguli Cheshta Rupa, Sambhashana Kale Anguli Cheshta Rupa, which translates to the kind of actions that we use, the kind of movement of the fingers or the hands while we are talking. So when I'm talking and when I'm moving my hands when I'm moving my fingers, I'm not moving my fingers with an intention to achieve a specific outcome or a specific result. I'm not doing it without any motive. Even it might be an intuitive, but I'm not aware about that motive, or I'm not. So if I'm aware about that, then that becomes my motive. Having a result doesn't mean that I have a motive. So prayojanam prayojanodeshaha. So since I don't have a motive, I'm not performing this action I'm not performing this action with any motive. So literally it is not possible to say that every action is always preceded by a motive. And the second Drishtanta that the Bhashyakara or the comment that is explained in the commentaries is that the action of the Shwasa Prashwasaha, that is the inhaling and the exhaling. So when we are performing the action of inhaling and exhaling, we are not performing it with a motive, but it just happens as it is. So Uchvasa Prashvasa Rupa Kriya, this action is also not preceded by a motive, but it is an activity. So we cannot claim that every activity is done with a motive. And the third example that is shown by the Bhashyakara or shown in the commentaries is that the Vilasaha Sukhodrega Prayukta Hasa Ganadi Rupa Kriya. So when we become so happy because of some since we achieve or something, so in that instance, if we are laughing or if we are singing or if we are dancing, see, that action is not done to achieve something. He is doing that kind of action because he already achieved something, not to achieve anything after that. So this kind of action, that is Sukhodrega Prayukta Hasa Ganadi Rupa Kriya, this action is an action, but it is not done by a motive. So if there are actions which are performed without any motive, we cannot claim that there is an invariable coexistence between the action and the motive. Whatever, if we are able to say that all the motives are preceded by, all the actions are preceded by a motive, then we are able to argue that there is an invariable coexistence between the action and motive. And if there is an action, then there should be a motive also. Since we cannot prove that there is an invariable coexistence, we cannot claim this or we cannot accuse this. This is the one Samadhana, one answer to the question from this angle. And there is also one more Samadhana, one more answer possible, which is you cannot ask this question at all because we are dealing with the illusory existence of the entities. Whenever an illusion happens, we does not ask for the prayojana. When we are having an illusion in the swapna, or whenever we are having an invalid cognition of a snake over the rope, see, it is not possible for us to ask for the prayojana. It just happens because of our ignorance. It is not happening with a motive. In the same way, why do we say that Brahma is the Jagat Karana? It is because the Brahma is the Vivartadhisthana and everything is avidya kalpita, everything is projected because of the avidya. So if an entity is projected because of the avidya, then we should not seek for the prayojana. It will happen if you have prayojana or not, it is another question. It will happen because of your ignorance. So this is another Vastavika Samadhana, actual Samadhana, but without emphasizing more on this actual Samadhana itself, the Bhashyakara and the commentators have done a very good analysis
regarding whatever that argument which was put forth by the Purvapakshis. So this is how I could possibly translate whatever I have said. So if there are any questions and if there is time, I can help. So, Karthik, it was a wonderful session. Thank you so much, especially the Sanskrit version, even though we may not understand the detailing of it, but it was really nice to listen. And yeah, when you gave the English version of it, it was very nice to understand that we really understood the Sanskrit version also. So thank you so much for that wonderful session. And again, evening, we have the session at 7 p.m. to 8 p.m. And the topic is Shankara's concept of Mithya and its application in enlightened life by Swami Bodhananda Saraswati. So we will end the session also with a small prayer, like Kayena Vacha Manasendriyeva Buddhyatmanava Pragrate Swabhav Karomi Atyat Sagalam Parasmai Narayanayati Samarpaya. So thank you and see you all again in the evening.